ওং নমো ভগবতে লোকনাথায় নমঃ। নমস্কার দর্শক বন্ধুরা, আবার একটি নতুন ভিডিও নিয়ে আমরা আপনাদের সামনে হাজির হয়েছি। বন্ধুরা, আজ 19শে জ্যৈষ্ঠ, ইংরাজি 3রা জুন, মঙ্গলবার। আজ পালিত হতে চলেছে বাবা লোকনাথের তিরোধান দিবস। বলা হয় যে ভক্ত বাবা লোকনাথের এই তিরোধান দিবস ভক্তিভরে পালন করেন, তার জীবনে কখনো বিপদ আপদ আসে না। তার জীবন থেকে সকল সমস্যা দূর করেন স্বয়ং বাবা লোকনাথ। আজ যারা বাবার বিশেষ পুজোয় ব্রতী হয়েছেন, তারা আজ ব্রতের পূর্ণ ফল লাভ করতে বাবার এই বিশেষ মন্ত্রটি মাত্র 108 বার জপ করুন। আর সময়ের অভাবে আজ যদি জপ করতে না পারে, তাহলে আজ মন্ত্রটি 108 বার শুধু শ্রবণ করুন। শ্রবণ করলেও মন্ত্রটি থেকে পূর্ণ ফল আপনারা লাভ করতে পারবেন। তবে আজ যারা কোনো কারণে বাবার বিশেষ পুজো করতে পারছেন না, তারাও যদি আজ বাবা লোকনাথের এই মন্ত্রটি শুধু শ্রবণ করতে পারেন, তাহলে তারাও আজ বাবার বিশেষ আশীর্বাদ লাভ করতে পারবে। তাদের জীবন থেকেও সকল প্রকার বিপদ আপদ দূর করবেন বাবা লোকনাথ। তবে বন্ধুরা, মন্ত্রটি আজ জপ করুন বা শ্রবণ করুন, যাই করুন না কেন, পুরো 108 বারই করবেন। অর্ধেক বা আংশিক শ্রবণ করে ছাড়লে বা জপ করে ছাড়লে মন্ত্র থেকে কোনো ফলই আপনারা পাবেন না। তাহলে আসুন বন্ধুরা, আমরা এবার 108 বার শ্রবণ করি বাবা লোকনাথে সেই শক্তিশালী মন্ত্রটি। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা। সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ওং পূর্ণ ব্রহ্ম শক্তি যথা লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा লোকনাথে চ সংস্থিতা সর্বরূপং স্বরূপং তং লোকনাথ নমাম্যহম। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं লোকনাথ নমাম্যহম। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्। ॐ पूर्णब्रह्मशक्ति यथा लोकनाथे च संस्थिता सर्वरूपं स्वरूपं तं लोकनाथ नमाम्यहम्।